अथ षष्ठाध्याये प्रथमः पादः। एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य नन्द्राः संयोगादयः पूर्वोऽभ्यासः उभे अभ्यस्तं जक्षित्यादयः षट् तुजादीनां दीर्घोऽभ्यासस्य लिटिधातोरनभ्यासस्य संयमोः श्लौ चङि दाश्वान् साह्वान् मीढ्वांश्च श्यङ्गः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे बन्धुनि बहुव्रीहौ वचि स्वपि यजादीनां किति ग्रहिज्या वै व्यधिवष्टि विचति वृश्चति पृच्छति भृज्यतीनां ङिति च लिट्यभ्यासस्योभयेषां स्वापेश्चङि स्वपि स्यमि व्येयां यङि न वशः चायः की स्फायः स्फी निष्ठायां स्त्यः प्रपूर्वस्य द्रवमूर्तिस्पर्शयोः स्यः प्रतेश्च विभाषाभ्यवपूर्वस्य श्रितं पाके प्यायः पी लीड्यङोश्च विभाषा श्वेः णौ च संश्चङ्गोः वः सम्प्रसारणमभ्यस्तस्य च बहुलं छन्दसि चायः की अपस्पृधेथामानृचुरानृहुश्चित्युषे तित्याज श्राताः श्रितमाशीराशीर्ताः न सम्प्रसारणे सम्प्रसारणं लिटिवयोयः वश्चास्यान्यतरस्यां किति वेयः ल्यपि च ज्यश्च व्यश्च विभाषापरेः आदे च उपदेशे शिति न व्यो लिटि स्फुरति स्फुलत्योर्घञि क्रीञ्जीनाम्नौ सिद्ध्यतेरपारलौकिके मीनाति मिनोति दीङ्गां ल्यपि च विभाषा लीयतेः खिदेश्छन्दसि अपगुरोणमुलि चिस्फुरोर्णौ प्रजने वीयतेः बिभेतेर्हेतुभये नित्यं स्मयतेः सृजिदृशोर्झल्यमकिति अनुदात्तस्य चरदुपधस्यान्यतरस्यां शीर्षन्श्छन्दसि ये च तद्धिते पद्दन्नो मास्हृन्निशसन् दोषन्यकैछकन्नुदन्नासैछस् प्रभृतिषु धात्वादेहे शः सः णो नः लोपो व्योर्वलि वेरप्रिक्तस्य हल्ङ्याभ्यो दीर्घात् सुतिस्य प्रिक्तं हल् एङ् ह्रस्वात् सम्बुद्धेः शेषच्छन्दसि बहुलं ह्रस्वस्य पिति कृतितुक् संहितायां छे च आङ्वाङ्गोश्च दीर्घात् पदान्ताद्वा इको यणचि एचो यवायावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजयौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्यधत्यूठ्सु आटश्च उपसर्गादृति धातौ वा सुप्यापिशलेः औतोंशसोः एङि पररूपम् ओमाङ्गोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा अकः सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्मात् छसो नः पुंसि ज्ञादिचि दीर्घाज्जसि च वा छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च ऋत उत् ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हसि च प्रकृत्यान्तः पादम् अव्यादवद्यादवक्रमुरव्रतायमवन्त्ववस्युषु च यजुष्युरः आपो जुषाणो वृष्णो वर्षिष्ठे अम्बेऽम्बालेऽम्बिके पूर्वे अङ्ग इत्यादौ च अनुदात्ते च कुधपरे अवपथासि च सर्वत्र विभाषा गोः अवङ्ग स्फोटायनस्य इन्द्रे च प्लुतप्रगृह्या अचि नित्यम् आङ्गोऽनुनासिकश्छन्दसि बहुलम् इको सवर्णे शाकल्यस्य ह्रस्वश्च ऋत्यकः अप्लुतवदुपस्थिते ई चाक्रवर्मणस्य दिव उत् एतत्तदोः सुलोपोकोरनैसमासे हलि
स्यच्छन्दसि बहुलं शोचिलोपे चेत् पादपूरणं सुट्कात् पूर्वः सम्परिभ्यां करोतौ भूषणे समवाये च उपात् प्रतियत्न वैकृतवाक्याध्याहारेषु किरतौ लवने हिंसायां प्रतेश्च अपाच्चतुष्पाच्छकुनिष्वालेखने कुस्तुम्बुरूणि जातिः अपरस्पराः क्रिया सातत्ये गोष्पदं सेविता सेवितप्रमाणेषु आस्पदं प्रतिष्ठायाम् आश्चर्यमनित्ये वर्चस्के वस्करः अपस्करो रथाङ्गं विष्किरः शकुनौ वा ह्रस्वाच्चन्द्रोत्तरपदे मन्त्रे प्रतिष्कशश्चकशेः प्रस्कण्व हरिश्चन्द्रावृषि मस्करमस्करिणौ वेणुपरिव्राजकयोः कास्तीराजस्तुन्दे नगरे पारस्करप्रभृतीनि च संज्ञायाम् अनुदात्तं पदमेकवर्जं कर्षात्त्वतो घयोऽन्त उदात्तः उञ्छादीनां च अनुदात्तस्य च यत्रोदात्तलोपः धातोः चितः तद्धितस्य कितः तिसृभ्यो जसः चतुरः शशि सावेकाचस्तृतीयादिर्विभक्तिः अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे अञ्चेश्छन्दस्य सर्वनामस्थानम् ऊडिदं पदाद्यपुम्रैद्युभ्यः अष्टनो दीर्घात् शतुरनुमो नद्यजादी उदात्तयणो हल् पूर्वात् नोङ् धात्वोः ह्रस्वनुड्भ्यां मतुप् नामन्यतरस्यां ज्ञेयाश्छन्दसि बहुलं षट् त्रिचतुर्भ्यो हलादिः झल्युपोत्तमं विभाषाभाषायां न गोष्वन्साववर्णराडङ्कृङ्कृद्भ्यः दिवो झल् नृचान्यतरस्यां तित्स्वरितं तास्यनुदात्तेङ्गिददुपदेशाल्लसार्वधातुकमनुदात्तमह्न्विङोः आदिः सिचोऽन्यतरस्यां स्वपादिहिंसामच्यनिटि अभ्यस्तानामादिः अनुदात्ते च सर्वस्य सुपि भीह्रीभ्रीहुमदजनधनदरिद्राजागरां प्रत्ययात् पूर्वं पिति लिति आदिर्णमुल्यन्यतरस्याम् अचः कर्तृयकि थलि च सेटि दन्तो वा इनित्यादिर्नित्यम् आमन्त्रितस्य च पथिमथोः सर्वनामस्थाने अन्तश्च तवै युगपत् क्षयो निवासे जयः करणं वृषादीनां च संज्ञायामुपमानं निष्ठा च द्व्यजनात् शुष्कधृष्टौ आशितः कर्ता रिक्ते विभाषा जुष्टार्पिते च छन्दसि नित्यं मन्त्रे युष्मदस्मदोर्ङसि ङै च यतो नावः ईडवन्दव्रीशंसदुहां ण्यतः विभाषा वेण्विन्धानयोः त्यागरागहासकुहश्वठक्रथानाम् उपोत्तमं रीति चङ्यन्यतरस्यां मतोः पूर्वमात् संज्ञायां स्त्रियाम् अन्तोवत्याः ईवत्याः चौ समासस्य इति षष्ठाध्याये प्रथमः पादः। अथ षष्ठाध्याये द्वितीयः पादः। बहुव्रीहौ प्रकृत्या पूर्वपदं तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीयाकृत्याः वर्णो वर्णेष्वनेते गाधलवणयोः प्रमाणे दायाद्यं दायादे प्रतिबन्धिचिरकृच्छ्रयोः पदे पदेशे निवाते वातत्राणे शारदेनार्तवे अध्वर्युकषाययोर्जातौ सदृशप्रतिरूपयोः सादृश्ये द्विगौ प्रमाणे गन्तव्यपण्यं वाणिजे मात्रोपज्योपक्रमच्छाये नपुंसके सुखप्रिययोर्हिते प्रीतौ च स्वं स्वामिनि पत्या वैश्वर्ये न भूवाक्चिद्दिधिषु वा भुवनम् आशङ्काबाधने दीयस्सु सम्भावने पूर्वे भूतपूर्वे सविधसनीडसमर्यादसवेशसदेशेषु सामीप्ये विस्पष्टादीनि गुणवचनेषु स्रज्यावमकन् पापवत्सु भावे कर्मधारये कुमारश्च
आदिः प्रत्येनसि पूगेष्वन्यतरस्याम् इगन्तकालकपालभगालशरावेषु द्विगौ बह्वन्यतरस्यां दिष्टिवितस्त्योश्च सप्तमी सिद्धशुष्कपक्वबन्धेष्वकालात् परिप्रत्युपापा वर्ज्यमाना होरात्रावयवेषु राजन्यबहुवचनद्वन्द्वेन्धकवृष्णिषु संख्या आचार्योपसर्जनश्चान्ते वासी कार्तकौजपादयश्च महान् व्रीह्यपरहणगृष्टीश्वासजाबालभारभारतहैलीहिलरौरवप्रवृद्धेषु क्षुल्लकश्च वैश्वदेवे उष्ट्रः सादिवाम्योः गौः सादसादिसारथिषु कुरुगार्हपत रिक्तगुर्वसूतजरत्यश्लीलदृढरूपा पारेवडवा तैथिलकद्रुः पण्यकम्बलो दासीभाराणां च चतुर्थी तदर्थे अर्थे क्ते च कर्मधारये निष्ठा अहीने द्वितीया तृतीया कर्मणि गतिरनन्तरः तादौ च नितिकृत्यतौ तवैचान्तश्च युगपत् अनिगन्तोञ्चतौ वप्रत्यये न्यधी च ईषदन्यतरस्यां हिरण्यपरिमाणं धने प्रथमोचिरोपसम्पत्तौ कतरकतमौ कर्मधारये आर्यो ब्राह्मणकुमारयोः राजा च षष्ठी प्रत्येनसि क्ते नित्यार्थे ग्रामः शिल्पिनी राजा च प्रशंसायाम् आदिरुदात्तः सप्तमी हारिणौ धर्म्ये हरणे युक्ते च विभाषाध्यक्षे पापं च शिल्पिनी गोत्रान्ते वासि माणव ब्राह्मणेषु क्षेपे अंगानि मैरेये भक्ताख्यास्तदर्थेषु गोबिडालसिंहसैन्धवेषूपमाने अर्के जीविकार्थे प्राचां क्रीडायाम् अणिनियुक्ते शिल्पिनी चाक्रियः संज्ञायां च गोतन्तियवं पाले ऋणि उपमानं शब्दार्थप्रकृतावेव युक्तारोह्यादयश्च दीर्घकाशतुषभ्राष्ट्रवटंजे अन्त्यात् पूर्वं बह्वचः ग्रामे निवसन्तः घोषादिषु च छात्र्यादयः शालायां प्रस्थे वृद्धमकर्क्यादीनां मालादीनां च अमहन्नवं नगरेऽनुदीचाम् अरमे चावर्णं द्विय च त्रिय च न भूताधिकसञ्जीवमद्राश्मकज्जलम् अन्तः सर्वं गुणकार्त्स्न्ये संज्ञायां गिरिनिकाययोः कुमार्यां वयसि उदके केवले द्विगौ क्रतौ सभायां नपुंसके पुरे प्राचाम् अरिष्टगौडपूर्वे च न हास्तिनफलकमार्देयाः कुसूलकूपकुम्भशालं बिले दिक्शब्दा ग्रामजनपदाख्यानचानराटेषु आचार्योपसर्जनश्चान्ते वासिनि उत्तरपदवृद्धौ सर्वं च बहुव्रीहौ विश्वं संज्ञायाम् उदराश्वेषुषु क्षेपे नदीबन्धुनि निष्ठोपसर्गपूर्वमन्यतरस्याम् उत्तरपदादिः कर्णवर्णलक्षणात् संज्ञौपम्ययोश्च कण्ठपृष्ठग्रीवाजङ्घं च शृङ्गमवस्थायां च नयोजरमरमित्रमृताः सोर्मनसि अलोमोषसि कृत्वादयश्च आद्युदात्तं द्व्यच्छन्दसि वीरवीर्यौ च कूलतीरतूलमूलशालाक्षसममव्ययीभावे कंसमन्थशूर्पपाह्यकाण्डं द्विगौ तत्पुरुषे शालायां नपुंसके कन्था च आदिश्चिहणादीनां चेलखेटकटुककाण्डं गर्हायां चीरमुपमानं पललसूपशाकं मिश्रे कूलसूदस्थलकर्षाः संज्ञायाम् अकर्मधारये राज्यं वर्ग्यादयश्च पुत्रः पुंभ्यः नाचार्यराजर्त्विक् संयुक्तज्ञात्याख्येभ्यः चूर्णादीन्यप्राणिषष्ठ्याः षट् च काण्डादीनि कुण्डं वनं प्रकृत्या भगालं
शीतेर्नित्या बह्वज बहुव्रीहावभसत् गतिकारकोपपदात्कृत उभे वनस्पत्यादिषु युगपत् देवताद्वन्द्वे च नोत्तरपदेऽनुदात्तादाव पृथिवीरुद्रपूषमन्थिषु अन्तः थाथ घञ्क्ताजबित्रकाणां सूपमानात्क्तः संज्ञायामनाचितादीनां प्रवृद्धादीनां च कारकाद्दत्तश्रुतयोरेवाशिषि इत्थं भूतेन कृतमिति च अनोभावकर्मवचनः मनक्तिन् व्याख्यानशयनासनस्थानयाजकादिक्रीताः सप्तम्याः पुण्यम् ऊनार्थकलहं तृतीयायाः मिश्रं चानुपसर्गमसन्धौ नयो गुणप्रतिषेधे सम्पाद्यर्हहितालमर्थास्तद्धिताः ययतोश्चातदर्थे अच्कावशक्तौ आक्रोशे च संज्ञायां कृत्योकेष्णुच्चार्वादयश्च विभाषा त्रिन्नतीक्ष्णशुचिषु बहुव्रीहाविदमेतत्तद्भ्यः प्रथमपूरणयोः क्रियागणने संख्यायाः स्तनः विभाषा छन्दसि संज्ञायां मित्राजिनयोः व्यवायिनोऽन्तरं मुखं स्वाङ्गं नाव्ययदिक्शब्दगोमहत् स्थूलमुष्टिपृथुवत्सेभ्यः निष्ठोपमानादन्यतरस्यां जातिकालसुखादिभ्यो नाच्छादनात् क्तो कृतमितप्रतिपन्नाः वा जाते नयसुभ्यां कपि पूर्वं ह्रस्वान्तेन्त्यात् पूर्वं बहोर्नैवदुत्तरपदभूम्नि न गुणादयो वयवाः उपसर्गात् स्वाङ्गं ध्रुवमपरशु वनं समासे अन्तः अन्तश्च न निविभ्यां परेरभितो भाविमण्डलं प्रादस्वाङ्गं संज्ञायां निरुदकादीनि च अभेर्मुखम् अपाच्च स्फिगपूतवीणाञ्जोध्वकुक्षिसीरनाम च अधेरुपरिस्थम् अनोरप्रधानकनीयसी पुरुषश्चान्वादिष्टः अतेरकृत्पदे नेरनिधाने प्रतेरन्स्वादयस्तत्पुरुषे उपाद द्व्यजजिनमगौरादयः सौरवक्षेपणे विभाषोत्पुच्छे द्वित्रिभ्यां पादन्मूर्धसु बहुव्रीहौ सख्थं चाक्रान्तात् परादिश्छन्दसि बहुलम् इति षष्ठाध्याये द्वितीयः पादः। अथ षष्ठाध्याये तृतीयः पादः। अलुगुत्तरपदे पञ्चम्याः स्तोकादिभ्यः ओजः सहोम्भसस्तमसस्तृतीयायाः मनसः संज्ञायाम् आज्यायिनि च आत्मनश्च वैयाकरणाख्यायां चतुर्थ्याः परस्य च हलदन्तात् सप्तम्याः संज्ञायां कारनाम्नि च प्राचां हलादौ मध्याद् गुरौ अमूर्धमस्तकात् स्वाङ्गादकामे बन्धे च विभाषा तत्पुरुषे कृतिबहुलं प्रावृट् शरत्कालदिवांजे विभाषा वर्षक्षरशरवरात् घकालतनेषु कालनाम्नः शयवासवासिष्वकालात् नेन सिद्धबध्नातिषु च स्थे च भाषायां षष्ठ्या आक्रोशे पुत्रेण्यतरस्यां ऋतो विद्यायोनिसम्बन्धेभ्यः विभाषा स्वश्रीपत्योः आनङ् ऋतो द्वन्द्वे देवताद्वन्द्वे च ईदग्नेः सोमवरुणयोः इद्वृद्धौ दिवो द्यावा दिवसश्च पृथिव्याम् उषासोषसः मातरपितरावुदीचां पितरा मातरा च छन्दसि स्त्रियः पुंवद् भाषितपुंस्कादनोङ् समानाधिकरणे स्त्रियामपूरणीप्रियादिषु तसिलादिष्वा कृत्वसुचः क्यङ्मानिनोश्च न कोपधायाः संज्ञापूरण्योश्च वृद्धिनिमित्तस्य च तद्धितस्या रक्तविकारे स्वाङ्गाच्चेतः जातेश्च पुंवत् कर्मधारय जातीयदेशीयेषु
घरूपकल्पचेलड ब्रुव गोत्र मतः तेषु न्योने काचो ह्रस्वः नद्याः शेषस्यान्यतरस्याम् उगितश्च आनमहतः समानाधिकरणजातीययोः द्व्यष्टनः संख्यायाम बहुव्रीह्यशीत्योः त्रयस्त्रयः विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम् हृदयस्य हृल्लेखयदण्लासेषु वा शोकश्यै रोगेषु पादस्य पदाज्याति गोपहतेषु पद्यत्यतदर्थे हिमकाशिहतिषु च ऋचहस्ये वा घोषमिश्रशब्देषु उदकस्योदः संज्ञायां पेषं वासवाहनधिषु च एकहलादौ पूरयितव्येन्यतरस्यां मन्थौदनसक्तुबिन्दुवज्रभारहारवीवधगाहेषु च इको ह्रस्वोऽङ्ग्यो गालवस्य एकतद्धिते च ज्ञापोः संज्ञा छन्दसोर्बहुलं त्वे च इष्टकेशीकामालानां चिततूलभारिषु खित्यनव्ययस्य अरुर्द्विषदजन्तस्य मुम् इच एकाचों प्रत्ययवच्च वाचं यमपुरन्दरौ च कारे सत्यागदस्य श्येनतिलस्य पातेये रात्रेः कृतिविभाषा न लोपो नयः तस्मान्नुडचि न भ्राण न पान न वेदा नासत्या न मुचि न कुल नख न पुंसक नक्षत्र नक्रनाकेषु प्रकृत्या एकादिश्चैकस्य चादुक न गोप्राणिष्वन्यतरस्यां सहस्य सहसंज्ञायां ग्रन्थान्ताधिके च द्वितीये चानुपाख्ये अव्ययीभावे चाकाले वोपसर्जनस्य प्रकृत्या शिशि समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु ज्योतिर्जनपदरात्रिनाभिनाम गोत्ररूपस्थानवर्णवयोवचनबन्धुषु चरणे ब्रह्मचारिणि तीर्थेये विभाषोदरे दृग्दृशवतुषु इदं किमोरीष्की आसर्वनाम्नः विश्वग्देवयोश्च तेरत्र्यञ्चतौ वप्रत्यये समः समी तिरसस्तिर्यलोपे सहस्य सध्रिः सधमादस्थयोश्छन्दसि द्व्यन्तरुपसर्गेभ्योपईत ऊदनोर्देशे अषष्ठ्य तृतीयास्थस्यान्यस्य दुगाशीराशास्थास्थितोत्सु कोटिकारकरागच्छेषु अर्थे विभाषा कोह कत्तत्पुरुषेचि रथवदयोश्च त्रिणे च जातौ कापथ्यक्षयोः ईषदर्थे विभाषा पुरुषे कवं चोष्णे पथिच्चन्दसि पृषोदरादीनि यथोपदिष्टम् संख्याविसाय पूर्वस्याह्नस्याहनन्यतरस्यां ङौ ढ्रलोपे पूर्वस्य दीर्घोणः सहिव होरोदवर्णस्य साढ्यै साढ्वा साढेति निगमे संहितायां करणे लक्षणस्याविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य न हि वृत्तिवृषिव्यधिरुचिसहितनिषुक्वौ वनगिर्योः संज्ञायां कोटरकिंशुलुकादीनां वले मतौ बह्वचो नजिरादीनां शरादीनां च इको वहे पीलोः उपसर्गस्य घञ्यमनुष्ये बहुलम् इकः काशे दस्ति अष्टनः संज्ञायां छन्दसि च चितेः कपि विश्वस्य वसुराटोः नरे संज्ञायां मित्रे चर्षौ मन्त्रे सोमाश्वेन्द्रिय विश्वदेव्यस्य मतौ ओषधेश्च विभक्तावप्रथमायां ऋचि तु नु घ मक्षु तं कुत्रोरुष्याणाम् इकः सुयि द्व्यचोतस्तिङः निपातस्य च अन्येषामपि दृश्यते चौ सम्प्रसारणस्य इति षष्ठाध्याये तृतीयः पादः। अथ षष्ठाध्याये चतुर्थः पादः।
अंगस्य हलः नामी न तिसरी च तस्री छन्दस्युभयथा नरे च नोपधायाः सर्वनामस्थाने च संबुद्धौ वाषपूर्वस्य निगमे शान्तमहतः संयोगस्य अपत्रिंत्रिच स्वश्री नप्त्री नेष्ट्री त्वष्ट्री क्षत्री होत्री पोत्री प्रशास्त्रीणाम् इन्हन् पूषार्यमणां शौ सौ च अत्वसन्तस्य च धातोः अनुनासिकस्य क्विझलोः क्ङिति अज्झनगमां सनि तनोतेर्विभाषा क्रमश्चक्त्वी छुओः षूडनुनासिके च ज्वर त्वर श्रिव्यविमवामुपधायाश्च राल्लोपः असिद्धवदत्राभात् स्नान्नलोपः अनिदितां हल उपधायाः क्ङिति दंश सैञ्ज स्वैञ्जां शपि रैञ्जेश्च घञि च भावकरणयोः स्यदो जवे अवोदैधौदमप्रश्रथ हिमश्रथाः नाञ्चेः पूजायां क्त्विस्कन्दिस्यन्दोः जान्तनशां विभाषा भञ्जेश्च चिणि शासयिदं हलोः शाहौ हन्तेर्जः अनुदात्तोपदेशवनतितनोत्यादीनामनुनासिकलोपो झलि क्ङिति वाल्यपि नक्तिचिदीर्घश्च गमः क्वौ विड्वनोरनुनासिकः स्यात् जनसनखनां सैञ्झलोः ये विभाषा तनोतेर्यकि सनः क्तिचि लोपश्चास्यान्यतरस्याम् आर्धधातुके भ्रस्जोरोपधयो रमन्यतरस्याम् अतो लोपः यस्य हलः क्यस्य विभाषा णेरनिटि निष्ठायां सेटि जनिता मन्त्रे शमिता यज्ञे अयामन्ताल्वाय्येतन्विष्णुषु ल्यपि लघुपूर्वात् विभाषापः युप्लुओ दीर्घश्छन्दसि क्षियः निष्ठायामण्यदर्थे वाक्रोशदैन्ययोः स्यसिच सियुट्-तासिषु भावकर्मणोरुपदेशे झनग्रहदृशां वा चिणवदिट् च दीङ्गो युडचि क्ङिति आतो लोप इटि च ईद्यति घूमास्थागापाजहाति सांहलि एर्लिङि वान्यस्य संयोगादेः न ल्यपि मयतेरिदन्यतरस्याम् लुङ् लङ् ऋङ् क्ष्वडुदात्तः आडजादीनां छन्दस्यपि दृश्यते न माङ्योगे बहुलं छन्दस्य माङ्योगेऽपि इरयोरे अचिष्णुधातुभ्रुवां युवोर्यङ्वङौ अभ्यासस्यासवर्णे स्त्रियाः वांशसोः इणो यण् एरनेकाचो संयोगपूर्वस्य ओः सुपि वर्षाभ्वश्च न भूसुधियोः छन्दस्युभयथा विष्णुओः सार्वधातुके भुव वुग् लुङ्लिटोः ऊदुपधाया गोहः दोषोणौ वा चित्तविरागे मितां ह्रस्वः चिण्णमुलोर्दीर्घोऽन्यतरस्यां खचि ह्रस्वः ह्लादो निष्ठायां छादेर्घे द्व्युपसर्गस्य इस्मन्त्रन् क्विषु च गमहनजनखनघसां लोपः क्ङित्यनङि तनिपत्योश्छन्दसि घसि भसोर्हलि च हुझल्भ्यो हेर्धिः श्रु श्रीणु प्री क्री व्रीभ्यश्छन्दसि अङितश्च चिणो लुक् अतो हेः उतश्च प्रत्ययाद संयोगपूर्वात् लोपश्चास्यान्यतरस्यां मोः नित्यं करोतेः ये च अत उत सार्वधातुके श्नसोरल्लोपः श्नाभ्यस्तयोरातः ईहल्यघोः इद दरिद्रस्य भियोऽन्यतरस्यां जहातेश्च आचहौ लोपो यि घ्वसोरेर्धावभ्यासलोपश्च अत एकहल् मध्येनादेशादेर्लिटि थलि च सेटि त्रिफलभजत्रपश्च राधो हिंसायां वाज्रीभ्रमुत्रसां फणां च सप्तानां न शसददवादिगुणानाम् अर्वणस्त्रसावनयः मघवा बहुलं भस्य पादः पत्
वसोः सम्प्रसारणं वाह ऊठ श्वयुवमघो नाम तद्धिते अल्लोपोनः षपूर्वहन्धृतराज्यामणि विभाषाङिष्योः न संयोगाद्वमन्तात् अचः उदयीत् आतो धातोः मन्त्रेष्वाङ्ग्यादेरात्मनः तिविंशतेर्डिति टेः नस्तद्धिते अह्नष्टखोरेव ओर्गुणः ढेलोपो कद्र्वाः यस्येति च सूर्यतिष्यागस्त्यमत्स्यानां य उपधायाः हलस्तद्धितस्य आपत्यस्य च तद्धितेनाति क्यच्व्योश्च बिल्वकादिभ्यश्चस्य लुक् तुरिष्ठे मेयहसु टेः स्थूलदूरयुव ह्रस्वक्षिप्रक्षुद्राणां यणादिपरं पूर्वस्य च गुणः प्रियस्थिरस्फिरोरुबहुलगुरुवृद्धत्रिप्रदीर्घवृन्दारकाणां प्रस्थस्फवर्बंहि गर्वर्षित्रब्ध्राघिवृन्दाः बहोर्लोपो भूच बहोः इष्ठस्य इट् च ज्यादादीयसः ररितो हलादेर्लघोः विभाषर्जोश्छन्दसि प्रकृत्यैकाच् इदण्यनपत्ये गाथि विदधि केशि गणिपणिनश्च संयोगादिश्च अन् ये चाभावकर्मणोः आत्मा ध्वानौखे न मपूर्वोपत्ये वर्मणः ब्राह्मो जातौ कारमस्ताच्छील्ये औक्षमनपत्ये दाण्डिनायन हास्तिनायनाथर्वणिकजैह्माशिनेयवाशिनायनि भ्रौणहत्य दैवत्यसारवैक्ष्वाक मैत्रेय हिरण्मयानि ऋत्व्य वास्त्व्य वास्त्वमाध्वी हिरण्ययानि छन्दसि। इति षष्ठाध्याये चतुर्थः पादः।